आरम्भं कुर्मः। ॐ सहना भवतु, सहनौ भुनक्तु, सह वीर्यङ्करवावहै, तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। वयं शान्तिमन्त्राणाम् अवलोकनं कुर्वन्तः स्मः। तत्र विशिष्य नमो वाचे इत्यस्य शान्तिमन्त्रस्य चिन्तनं कुर्वन्तः स्मः। पूर्णः मन्त्रः गते पर्याये श्रावितः। तत्रापि विशिष्य नमो वाचे याचोदिता याचानुदिता तस्यै वाचे नमो नमो, वाचे नमो वाचस्पतये नम ऋषिभ्यो मन्त्रकृद्भ्यो मन्त्रपतिभ्यो मां ऋषयः मन्त्रकृतो मन्त्रपतयः परादुः माहं ऋषीन् मन्त्रकृतो मन्त्रपतीन् परादाम्। एतावत्पर्यन्तम् अस्माभिः पठितम्। अस्य सारः तावत् विशिष्य अयं मन्त्रः शान्तिमन्त्रः तैत्तिरीय आरण्यकस्य चतुर्थप्रपाठके वर्तते। तस्य शान्तिमन्त्रत्वेन वर्तते प्रवर्ग्य अनुष्ठानं, वैदिकम् अनुष्ठानं। शिरो वा एतद्यज्ञस्य यत् प्रवर्ग्यः इति स्वयं वेदः वदति। यज्ञस्य शिरस्थानीयं प्रवर्ग्यानुष्ठानं। तादृशम् अनुष्ठानं अनुष्ठानादिकं वैदिक अनुष्ठानादिकं सर्वमपि वेदमन्त्राधारितं। वेदमन्त्राः तावत् वागाधारिताः। वाचा विना वेदमन्त्राः न सन्ति। वेदमन्त्रैर्विना वैदिकानुष्ठानं नास्ति। वैदिकानुष्ठानेन विना लोकस्य शान्तिः समृद्धिर्वा नास्ति इति वैदिकं मतम्। अतः सर्वस्य आधारभूतता वाचि वर्तते। तस्मात् अस्मिन् मन्त्रे वाचः एव प्राशस्त्यम् विशिष्य तत्र प्रदर्शितम्। उदिता वाक् अनुदिता वाक् इति द्विविधाः अपि वाचः, द्विविधा अपि प्रस्तुताः। तदेव वैशिष्ट्यम्। या वाक् उच्चारिता, या वाक् इतः परम् उच्चारिता भविष्यति, उदिता अनुदिता इति उभयविधवाचः अपि नमस्कारः इति। अनन्तरं वाचस्पतये नमः। तस्यापि नाना अर्थाः गतपर्याये दृष्टाः। विशिष्य तत्रापि ऋषयः विशिष्टाः ये मन्त्रकृतः मन्त्रपतयः मन्त्राणाम् आविष्कर्तारः मन्त्रपरम्परायाः पालकाः तेभ्यः अपि नमस्कारः उक्तः। अहं ऋषीन् न परित्यजामि, ऋषयः मां न परित्यजन्तु इति प्रार्थना। तद् वैशिष्ट्यम्। ये वयं नानाकर्मसु निरताः अस्माकं वेदसम्प्रदाये बद्धादरतां दर्शयितुम् एतद् वाक्यम् अत्यन्तमेव स्मर्तव्यम्। अहं ऋषीन् न त्यजामि, ऋषयः मां न त्यजन्तु इति। एतदेव प्रायः अग्रे महाभारते धर्मो रक्षति रक्षितः, रक्षितः धर्मः रक्षति इति अस्ति खलु। एवमेव वयं ऋषीन् न त्यजामः चेत् ऋषयः अस्मान् न त्यजन्ति। तस्मात् ऋषिपरम्परायाः पालनम् अस्माकं कर्तव्यम् इति स्वयं मन्त्रे यदुक्तम्
तस्यैव अग्रे तत्र महाभारतादिषु धर्मो रक्षति रक्षितः इत्यादि रूपेण आगतमस्ति इति इदानीं भाति। इतः परं मन्त्रस्य अग्रिमभागः अस्माभिः चिन्तनीयः। वाक्, वाचस्पतिः, ऋषिः एते त्रयः स्तुताः, नमस्कृताः, प्रणताः। अग्रे वैश्वदेवीं वाचमुद्यासगं शिवामदस्ताञ्जुष्टां देवेभ्यः शर्म मेद्यौ शर्म पृथिवी शर्म विश्वमिदं जगत् शर्म चन्द्रश्च सूर्यश्च शर्म ब्रह्म प्रजापति। अयं भागः इदानीं चिन्तनीयः। तत्र भाष्यं किमस्ति इति पश्यामः। इतोपि मन्त्रः दीर्घः, तं पश्यामः। वैश्वदेवीं वाचमुद्यासम्, अहं वाचमुद्यासं तत्त्वरूपया वाचा वाचः वदिता भूयासम्। अहं नाम ऋषीन् वाचस्पतिं वाचं च प्रणतवान्, तस्मात् मम वाक्सामर्थ्यं वर्धितं भवतु। कीदृशं वाक्सामर्थ्यम् इति चेत् स्तुतिरूपं वाक्सामर्थ्यम्। केषां स्तुतिः? वैश्वदेवीं, वैश्वदेवीं वाचम् उद्यासं। वाक् इत्यस्य विशेषणं वैश्वदेवी इति। वैश्वदेवी वाक्, विश्वे देवाः, सर्वे देवाः, सर्वदेव विषयां सर्वान् देवान् अहं प्रणमामि। तादृश प्रणतिरूप वाक् मम मुखात् निःसृता भवतु। अत्र वैश्वदेवीं वाचमुद्यासम् इत्यनेनैव वैशिष्ट्यमस्ति। तत्र द्वित्रचिन्तनानि कर्तुं शक्यते। वेदे एव सर्वेषां देवानां तत्र आदरः प्रदर्शनीयः। सर्वेपि देवाः, तत्र अहं श्रेष्ठः भवान् श्रेष्ठः इत्यादि नास्ति। सर्वेपि देवाः विशिष्टाः एव। तत्र देवेषु तारतम्यं न कर्तव्यम्। सर्वदेव विषयां वाचं वदेयम् इति प्रार्थना अस्ति। वैश्वदेवीं वाचमुद्यासम्। तत्र शिव विष्णु अभेदः सनातनधर्मे एव तद्विषये क्लेशः जातः। यत्र मम देवः श्रेष्ठः तव देवः श्रेष्ठः इति तत् न भवेत् इत्येतत् अनेनैव ज्ञायते। वैश्वदेवीं सर्वदेव विषयां वाचम् उद्यासम्। अनन्तरं कीदृशीं वाचम् उद्यासं? तर्हि अस्मभ्यं सामरस्यम्, अस्माकं देवतानां विषये सामरस्यं, सम आदरः इत्येषः न अन्येन बोधनीयः अस्ति। वेदः एव सर्वधर्म समभाव इत्यादि वदन्ति खलु। तत्सर्वं पूर्वतः एव अत्र उक्तमस्ति वैश्वदेवीं वाचम् इति। तस्मात् सः विशिष्टः अंशः अत्र अस्माभिः स्मर्तव्यः। अनन्तरं वैश्वदेवीं वाचमुद्यासं शिवां वाचम् उद्यासम्। स्तुतिरूपेण देवेभ्यः सुखप्रदां शिवां वाचं वदेयं। मम वाक् कीदृशी भवेत्? शिवा भवेत्, नाम सुखप्रदा भवेत्। विशिष्य देवानां दृष्ट्या किं सुखं ददाति? देवाः स्तुतिप्रियाः। तस्मात् देवानां स्तुतिं कुर्मः चेत् तत् तेषां सुखं ददाति। तेन प्रीताः सन्तः अस्मान् ते अनुगृह्णन्ति। तस्मात् तादृशीं वाचं वदेयम् इति प्रार्थना। अनन्तरम् अदस्तां शिवामदस्ताम् इति तृतीय वाचः, तृतीयं विशेषणं। वैश्वदेवीं वाचमुद्यासं, शिवां वाचमुद्यासम्, अदस्तां वाचमुद्यासम् इति। अदस्ताम् इत्यस्य कः अर्थः? अनुक्षीणां, सम्पूर्णाम् इति। तन्नाम पूर्णां वाचं वदेयम् इति प्रार्थना। वयं किञ्चित् वक्तुम् उद्युक्ताः
तत् पूरयामः किं नाम सामीकृते न त्यजामः। संस्कृतभाषायां शास्त्रभाषायां कश्चन प्रयोगः अस्ति सामीकृते। सामीकृते इत्युक्ते किम्? अर्धं कृत्वा इत्यर्थः। अहम् अर्धवाक्यम् उच्चार्य तत्र न विरमामि, तर्हि पूर्णां करोमि। वयं मनसि किञ्चित् चिन्तयामः, तत् पूर्णतया वाचा अभिव्यञ्जनीयम्। तर्हि मम वाक् कीदृशी भवेत्? अननुक्षीणा, नाम पूर्णा, सम्पूर्णा भवेत् इति। सो अज्यूम् न कर्तव्यम्। अहम् एतावद् उक्तवान्, प्रायः तेन अवगतं स्यात् इति भावना न कर्तव्या। तर्हि यत् वक्तव्यं तत् पूर्णं करणीयम्। तस्मात् मम वाक् कीदृशी भवेत्? वैश्वदेवी भवेत्, शिवा भवेत्, अधस्था भवेत्। नाम एतत् देवान् उद्दिश्य ईदृशी वाक् यदि मम भवति तर्हि देवाः माम् अनुगृह्णन्ति इति अर्थः। तर्हि मम वाचि एतत् त्रैगुण्यं भवेत् इति प्रार्थना। लोके अपि एतेषां त्रयाणाम् आवश्यकता अस्ति। सर्वेपि सर्वेषां देवानां सम आदरः, कस्यापि विषये विरोधः न प्रकटनीयः। अनन्तरं या वाक् सुखं ददाति तादृशीं वाचं वदामः। अनन्तरं यच्च वक्तुम् उद्युक्ताः तद् परिपूर्णां कुर्मः तां वाचं। लेट् अस् नाट् अस्यूम् दट् द अदर् पर्सन् विल् अण्डर्स्टाण्ड्। एतावत् चिन्तनं कृतमस्ति वाचः विषये। अतः एतादृश वाचः अहं वदिता भूयासम् इति प्रार्थना। शिवामदस्ताम्। अनन्तरं जुष्टां देवेभ्यः देवेभ्यः दौर्लोकात्मको देवः मे शर्म सुखरूपः भवतु। एतेन किं भवति इति चेत् देवाः ये सन्ति, यदि मम वाक् ईदृशी अस्ति तर्हि देवः एतत् श्रुत्वा शर्म भवति, सुखरूपः भवति, सुखप्रदाता भवति। लोके अपि यः एवं परिपूर्णतया वाचं वदति सः he will communicate it completely. तेन कारणेन अन्येषां सन्तोषः भवति, कम्युनिकेशन विल बी कंप्लीट। अनुष्ठेये कर्मणि विघ्न परिहारेण अनुगृह्णातु इत्यर्थः। यतः शान्तिमन्त्र रूपः अस्ति तस्मात् देवाः शिवाम् अधस्ताम् अनन्तरं अन्यः अपि गुणः वैश्वदेवी एतादृशीं वाचं श्रुत्वा मम अनुष्ठेय कर्मणि विघ्न परिहारं कुर्वन्तु इति प्रार्थना। ते देवाः शर्म भवन्तु। शर्म इति चेत् सुखरूपाः भवन्तु। सुखमत्र कीदृशं? विघ्न परिहार रूपं सुखं ते देवाः प्रयच्छन्तु इति प्रार्थना। अनन्तरं शर्म मेद्यौः, शर्म पृथिवी, शर्म विश्वमिदं जगत्, शर्म चन्द्रश्च सूर्यश्च, शर्म ब्रह्म प्रजापति इति। तत्र के नाम एते देवाः मम सुखरूपाः भवन्तु इति। अन्ये के मम सुखं प्रयच्छन्तु इति चेत् शर्म मे द्यौः द्युलोकः नाम सूर्यः यत्र सञ्चरति, औटर् स्पेस् इति वदामः खलु, हेवन्, तत्र ततः मम सुखं प्राप्तं भवतु। शर्म मे द्यौः। अनन्तरं शर्म पृथिवी, भूमिः यत्र मया इदं कार्यं क्रियते, अनुष्ठान रूप कार्यं मया क्रियते, तस्मात् तत्रापि पृथिवी शर्म यच्छतु, तन्नाम सुखं ददातु इति। शर्म विश्वमिदं जगत्, सर्वतः अपि विश्वं नाम सर्वं, जगत्, जगत् नाम स्थावर जंगमात्मकं, स्थावर जंगमात्मकम् इदं जगत् शर्म भवतु, सुखरूपं भवतु।
अनन्तरं शर्मचन्द्रः अत्र जगत् इति पदमस्ति खलु तदपि वैशिष्ट्यम् आवहति द वर्ल्ड इज कॉल्ड एज जगत् गच्छति इति जगत् नाम अस्माकं भूमिः निरन्तरं चलनशीला इत्येतत् जगत्शब्दे एव निहितं वर्तते पृथिवी इज नॉट स्टेबल it is also not moving it is moving it is constantly moving इत्येतत् दर्शयितुम् अस्माकं शास्त्रे जगत् इति पदमेव प्रयुक्तमस्ति द वर्ल्ड इति यदा वयं वदामः अस्माकं द वर्ल्ड इत्यस्य संस्कृतपदं जगत् इति किं तत् गच्छति इति जगत् that which is constantly moving अतः this also indicates the astronomical knowledge यत् अस्माकं शास्त्रे निहितं पदेषु एव तत् ज्ञातं भवति तादृशानि पदानि ते प्रयुक्तवन्तः अतः समग्रम् इदं जगत् अपि शर्म यच्छतु शर्म चन्द्रः शर्म सूर्यः शर्म ब्रह्म प्रजापति ब्रह्म च प्रजापतिश्च मम सुखरूपाः भवन्तु इति तत्र ब्रह्मशब्दस्य प्रजापतिशब्दस्य च कः अर्थः इति चेत् तत्र भाष्ये स्पष्टीकृतं ब्रह्म जगत्कारणं वस्तु जगतः यत् कारणं यत् चैतन्यरूपं यत् सच्चिदानन्दरूपं परमात्मतत्त्वं तद् ब्रह्म इति उच्यते जगतः कारणभूतं वस्तु येन विना इदम् अयं प्रपञ्चः नास्ति तादृश कारणभूत वस्तु ब्रह्म अनन्तरं प्रजापतिः चतुर्मुखः तदपि भाष्यकारैः एव स्पष्टीकृतं जगत् सृष्टिकर्ता सः चतुर्मुखः सः अपि शर्म यच्छतु इति प्रार्थना अतः सर्वेभ्यः नाम सर्वदिग्भ्यः सर्वेभ्यः अपि अस्माकं सुखं भवतु इति प्रार्थना सर्वत्रापि एते सुखं प्रयच्छन्तु ते सुखं प्रयच्छन्तु इति न सर्वस्मादपि अस्माकं हितं भवतु इत्येव प्रार्थना सा वैदिकी विशाला सर्वमपि अन्तर्विभाव्य या प्रार्थना अस्ति तादृशी एव एषा प्रार्थना एतत् श्रुत्वा जुष्टां देवानां प्रियाम् इमां वाचं नाम सर्वेपि यत्र अन्तर्भाविताः एव्रीवन ऑल इन्क्लूसिव इति कारणेन एतादृशी वाक् देवानामपि प्रिया भवति तादृशीं वाचं श्रुत्वा एते सर्वेपि सुखं प्रयच्छन्तु इति अनन्तरं भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये इति अस्तु मम वाक् समीचीना खलु तया वाचा किं वदेयमहम् इति चेत् यदुक्तं पूर्वत्र वैश्वदेवीं वाचमुद्यासमिति तस्याः वाचः विषयभूतान् अर्थान् अस्य चतुर्थभागेन दर्शयति नाम एतत् सर्वं मम वाचा उच्चारयामि एतत् सर्वं मम अनुकूलं भवतु इत्येतत् प्रार्थ्यते येषां नामानि अहम् उच्चारयामि मम वाचा तया ये ये उच्चारिताः तत्तन्नाम्ना ते सर्वेपि मम सुखं कल्पयन्तु इति प्रार्थना भूतं वदिष्ये इति भूतम् आकाशादि पञ्चमहाभूतरूपं पञ्चमः आकाशः वायुः अग्निः आपः पृथिवी इति यानि पञ्चभूतानि सन्ति पञ्चमहाभूतानि सन्ति तानि अहं मम वाचा उच्चारयामि वाचा उच्चारणेन किं भवति इति चेत् एतत् सर्वम् अहं वदिष्ये मम अनुकूलं भवतु इत्येतत् प्रार्थयिष्ये पञ्चमहाभूतानि मम अनुकूलानि भवन्तु इति अहं प्रार्थनां करोमि इति पूर्वं प्रार्थना कृता खलु एवमेव प्रार्थना अनुवर्तते पञ्चमहाभूतानां सकाशात् अस्माकं हितं सिद्ध्यतु इति प्रार्थ्यते अनन्तरं
भुवनं वदिष्ये भुवनं पृथिव्यादिलोकस्वरूपम् भुवनम् इति शब्दस्य कः अर्थः पृथिव्यादिलोकस्वरूपम् पृथिव्यादिलोकः नाम कः इति चेत् 14 भुवनानि इति वदन्ति खलु भूः भुवः सुवः महः जनः तपः सत्यम् इति सप्तलोकाः अनन्तरम् उपरि अधः अपि सप्तलोकाः सन्ति अतल वितल सुतल तलातल रसातल महातल पाताल इति सप्त अधो विद्यमानाः लोकाः एते सर्वेपि भुवन शब्दवाच्याः एते एते अपि मम अनुकूलाः भवन्तु इति प्रार्थना सो वैडर कैनवास उक्तम् अनन्तरं मम शरीरं प्रत्यागत्य अत्रापि आनुकूल्यं बहिः सर्वम् अनुकूलं परन्तु अत्र आनुकूल्यं नास्ति चेत् तर्हि कार्यं सिद्ध्यति वा कार्यं न सिद्ध्यति तस्मात् तेजो वदिष्ये मम शरीरकान्तिः भवतु इति अहं प्रार्थनां करोमि एतद् विशिष्टम् इदानीम् अग्रे अपि अस्ति पश्यन्तु यशो वदिष्ये मम कीर्तिः भवतु इति अहं प्रार्थनां करोमि एतेन किं ज्ञातं भवति इति चेत् वेदकालस्य ऋषयः ये वेदमन्त्रान् अस्मभ्यं दत्तवन्तः they were not otherworldly अत्र यत् सुखं प्राप्तव्यम् अत्र यः सन्तोषः प्राप्तव्यः अत्र यः आनन्दः प्राप्तव्यः अत्र यद् वैशिष्ट्यं प्राप्तव्यं वित् आल् फोकस् one has to pursue one's ambitions now and here सर्वमपि वेदे परलोकसम्बद्धमेव इति नास्ति तर्हि मम शरीरकान्तिः भवतु इति प्रार्थना येन जनाः मत्तः आकृष्टाः भवन्तु इति प्रार्थना कोऽपि दोषः नास्ति तत्र अत्र अस्मिन् लोके साफल्यं सम्पादनीयं चेत् शरीरकान्तिः आवश्यकी शरीरकान्तिः कथम् आगच्छति स्वयं किं तत्र कास्मेटिक्स् उपयोगेन आगच्छति वा तेजः तथा आगच्छति वा इति चेत् कदाचित् तदपि आवश्यकम् किन्तु अस्माकं शास्त्रे कथं ब्रह्मवर्चः इति उच्यते स्वयं अनुष्ठानादिकम् अनुष्ठाने सम्यक् निष्ठः चेत् स्वयमेव तत्र प्रकाशः सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते इति ज्ञानं यदा तदा विद्यात् विवृद्धं सत्त्वमित्युत इति गीतायां तस्य उत्तरमस्ति शरीरे कान्तिः कदा आगच्छति बाह्य त्वचः कान्तिः तु नानाविध द्रव्य लेपनेन भवति अन्तः यत् सत्त्वमस्ति तस्य प्रकटीकरणं सात्विक जीवनं यदि वयं पालयामः स्वयमेव काचित् कान्तिः शरीरस्य अन्तर्भागात् तत्र प्रकटिता भवति सर्वद्वारेषु प्रकाशः उपजायते अत एव वयं पश्यामः केचन ऋषयः केचन महापुरुषाः ते भवन्ति चेत् तेषां शरीरं परितः हेलो इति भवति अस्माकं पुराणादिषु अपि श्रूयते इदानीमपि केषाञ्चन मुखदर्शनेन तादृशी कान्तिः अस्माभिः अनुभवितुं शक्या तत् कान्तिः कुतः इति चेत् तेषां सत्त्वगुणसकाशात् इति भगवद्गीता कथयति तस्मात् शरीरकान्तिः एषा एव शरीरकान्तिः किञ्चित् अन्यरूपेण योगशास्त्रे उक्ता अस्ति कायसम्पत् रूप लावण्य बल वज्र संहरणत्वानि कायसम्पत् इत्यपि उच्यते how much they were focused on developing their body योगशास्त्रे किञ्चित् किम् उक्तम् अस्ति रूप लावण्य बल वज्र संहरणत्वानि शरीरस्य सामर्थ्यं नाम एतत् चतुर्विधं भवेत् रूपं नाम proportionate shape and size of the various limbs शिरः हस्तौ इत्यादि यदस्ति तत्सर्वम् अङ्गवैकल्यं विना पूर्णतया भवेत् तद् रूपं लावण्यं नाम तत्र सौन्दर्यं
अनन्तरं बलं बलं नाम नानाविध भाराणां वहनसामर्थ्यम् उद्धरणसामर्थ्यं वयं शृणुमः खलु। भीमः भीमः वृक्षानेव उत्पाट्य क्षिपति स्म इति तादृशं बहिः बलप्रदर्शनं। वज्रसंहननत्वं नाम वज्र इव दृढकायता। तेन किं भवति इति चेत् बहिस्तात् आक्रमणं भवति चेत् शरीरस्य न कापि क्षतिः भवेत्। सो रेसिलियन्स् बलं वज्रसंहननत्वम् इत्यनयोः भेदः अस्ति। बलं यत् बहिः प्रकट्यते, वज्रसंहननत्वं नाम बहिस्तात् आक्रमणं भवति चेत् तत् सहनसामर्थ्यम्। एतत् सर्वमेव कायसम्पत्, द वेल्थ ऑफ द बॉडी इति उच्यते। तत् प्राप्तुं योगशास्त्रे अनुष्ठानानि उक्तानि सन्ति। अतः तत्सर्वमपि तत्र तेजस् शब्देन अन्तर्विभाव्यते। अतः एतत् दर्शयति यत् अस्मिन् शरीरे अहं स्वस्थः समर्थः कथं जीवेयम्। तद्विषये वेदस्य नैर्भर्यमस्ति। वैदिकं जीवनं नाम कीदृशम्? अहम् एषः महोदयः वैदिकमार्गे अस्ति इति चेत् किं चिन्तनम् आगच्छति? किञ्चित् मन्दिरं गच्छति, पूजादिकं करोति, सन्ध्यावन्दनं करोति इति अर्थः वा? अयमपि अर्थः। किन्तु यः शरीरकान्तिं वर्धयति, रूपं लावण्यं बलं वज्रसंहननत्वम् एतत् सर्वं यः वर्धयति, प्रतिदिनं व्यायामं करोति, प्रतिदिनं आरोग्यं संरक्षति, सः वैदिकमार्गे विद्यते। अतः वैदिकशब्दस्य अर्थः विशालः करणीयः। कदा वयं विशालं कर्तुं शक्नुमः? यदा वेदमन्त्रार्थं पठामः। तदा एव वेदः स्वयं किं वदति? शरीरकान्तिं वर्धयतु इति वदति। शरीरस्य यत् सामर्थ्यं प्राप्तव्यं तत्सर्वं करोतु इति वेदः वदति। It never advises to neglect the body इति वेदपठनेन वेदमन्त्रार्थचिन्तनेनैव ज्ञायते। अनन्तरं पश्यन्तु, यशो वदिष्ये मम यशप्राप्तिः भवतु इति अहं प्रार्थयामि। लोके कस्य वा यशः न आवश्यकः? सर्वस्यापि यशः आवश्यकः। उपनिषत्सु अपि बहुवारं यशशब्दः यशो जने सानि स्वाहा श्रेयान् वस्य सोसानि स्वाहा इति प्रार्थना अस्ति। अहं जनेषु यशस्वी भूयासम्, अहं सफलः, अयं श्रेष्ठः इति जनाः मां कथयन्तु इति अपि। नाट् बै हुक् एण्ड् क्रुक्, किमपि कृत्वा यशस्वी येन केन प्रकारेण प्रसिद्धपुरुषो भव, सः मार्गः न। अयं सम्यक् अनुष्ठाता, अयं सम्यक् अर्थं जानाति, अयं समीचीनं जीवनं यापयति एतादृशं यशः, अयं श्रेष्ठः नाम तत्रापि तैत्तिरीय उपनिषदि यशोजने सानि स्वाहा इत्यत्र एषः श्रेष्ठः आचार्यः इति प्रसिद्धिर्भवतु, येन अधिकाधिक छात्राः मत्समीपम् आगच्छन्तु, तेभ्यः अहं ब्रह्मज्ञानं बोधयामि, तदर्थं यशः आवश्यकम् इति तत्र भाष्ये स्पष्टीकृतम्। अतः मम प्रसिद्धिर्भवतु। किमर्थं प्रसिद्धिर्भवतु? सर्वेषां मनुष्याणां प्रसिद्धौ प्रसिद्धिः इष्टा एव, किञ्च अन्यदपि प्रयोजनमस्ति। एषः समीचीनः आचार्यः, सफलः आचार्यः, तस्मात् एतस्य समीपे आगत्य ब्रह्मविषये जानन्तु जनाः, तदर्थम् अहं यशस्वी भूयासम्। परम्परा संरक्षणार्थमपि यशः आवश्यकम्, तदर्थमपि मम कीर्तिः आवश्यकी। अतः वेदे तादृश एतदेव नास्ति। नाम अन्तः इच्छा भवति, बहिः तस्य प्रकटनाभावः न। सो नो ड्युअल पर्सनालिटी। यशः आवश्यकं, शरीरकान्तिः आवश्यकी, सर्वमपि आवश्यकम्। अतः एव भवन्तः चमकप्रश्नं पश्यन्तु।
शञ्च मे मयश्च मे प्रियञ्च मे नु कामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे तत्रापि यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे सीरञ्च मे लयश्च मरुतञ्च मे मृतञ्च मे अयक्ष्मञ्च मे नामयच्च मे जीवातुश्च मे दीर्घाजित्वञ्च मे न मित्रञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे सूषा च मे सुदिनञ्च मे इति चमकप्रश्नः पठनीयः। किं किं मे किं किं मह्यम् आवश्यकम् इति तत्र सम्यक् शयनमपि आवश्यकम् सम्यक् निद्रा आवश्यकी आरोग्यविषये स्पष्टज्ञानम् अतः वेदे सर्वमपि विस्पष्टं कथितमस्ति। इट्स् अ वेरी प्रैक्टिकल मैनुअल फॉर लाइफ द वेदास्। यथा यथा वेदस्य निकटं वयं गच्छामः तथा तथा जीवनस्य वास्तविकता तत्र वेदे कथं प्रतिफलिता अस्ति इति वयम् अवगन्तुं शक्नुमः। समीचीन निद्रा आवश्यकी प्रातः न समीचीन शय्या अपि आवश्यकी इत्यस्ति। समीचीन निद्रा कदा आगच्छति इति चेत् समीचीन शय्या तल्पादिकम् आवश्यकं। तल्पः उपाधानं सर्वम् आवश्यकं। तत्र समीचीन निद्रा आवश्यकी प्रातः सम्यक् उत्थानम् आवश्यकं समग्रदिनमपि सुखमयं भवेत्। यवाश्च मे गोधूमाश्च मे मसूराश्च मे प्रियंगवश्च मे सर्वविध धान्यम् आवश्यकम् इति प्रार्थनाकरणे कुत्रापि अस्माकं सुखजीवनाय मनुष्यलोकस्य सुखजीवनाय ऐहिकजीवनस्य यद्यत् सुखं ददाति अतः इट वास् नेवर अदर्वर्ल्डली निश्चयेन धैर्येण वयं वक्तुं शक्नुमः इहलोके यद्यत् सुखं प्रयच्छति तत्सर्वं प्रार्थयन्तु इति वेदः बोधयति। परन्तु सर्वस्यापि कश्चन कालखण्डः अस्ति। सर्वा मरणान्तम् एतदेव प्रार्थयेद्वा इति नास्ति। शैशवे अभ्यस्त विद्यानां यौवने विषयैषिणां वार्धके मुनिवृत्तीनां योगेन अन्ते तनुत्यजाम्। शैशवकाले सम्यक् पठनीयं यौवनकाले एतत् सर्वं प्रार्थनीयं प्राप्तव्यं च। अतः तत्र लज्जा वा एतद्वा न करणीयं प्रार्थनीयं प्राप्तव्यं च लौकिकसुखाय यद्यत् परन्तु किं करणीयं वार्धके मुनिवृत्तीनां यदा तद्वयः अतीतं तर्हि तत् त्यक्तव्यं वानप्रस्थजीवनं स्वीकरणीयम्। इदानीन्तन लोके किम् अस्ति मेटीरियलिस्टिक् गो औट् देर् एंड गेट इट इति अस्ति परन्तु तत् कथं त्यक्तव्यं मम शरीर सामर्थ्यं वयः यदा जातं तदा हाउ टू लीव इट इति वयं न जानीमः। अतः वी आर स्टक इन रिलेशनशिप स्टक इन पोसेशन स्टक इन प्रॉपर्टी स्टक इन सक्सेशन इश्यूज। अतः त्यक्त्वा तदानीन्तन काले राजानः स्वयं राज्यं त्यक्त्वा वनं गच्छन्ति स्म। अस्माकं किम् अस्माकं महत् साम्राज्यमस्ति तथा किमपि नास्ति। अतः टू विथ्ड्रा तदपि ज्ञातव्यं वार्धके मुनिवृत्तीनां योगेन अन्ते तनुत्यजाम्। अन्ते अहं मम मरणं मम हस्ते अहं यदा शरीरं त्यक्तुम् इच्छामि तदा त्यजामि इति तादृशं जीवने तत्र स्वातन्त्र्यं सामर्थ्यं सम्पादनीयम्। अतः यदा एतादृश लौकिकं सुखं यदस्ति तत् परिपूर्णतया प्राप्तव्यं परन्तु सर्वस्यापि देशः कालः च अस्ति। गार्हस्थ्य जीवने एतत् सर्वं प्रार्थनीयं। तदनन्तरं मुनिवृत्तिः मुनयः यथा सरलं जीवनं कुर्वन्ति तथा अस्माभिः जीवनं करणीयम्। अतः वेरी साइंटिफिक वेरी सिस्टमैटिक प्लानिंग अस्ति अस्माकं वेदे कदा किं प्रार्थनीयम् इन पर्स्यूट ऑफ व्हाट एट व्हाट टाइम इति स्पष्टता अस्ति। अतः तद्विषये कन्फ्यूषन् एव नास्ति अस्माकं शास्त्रे। तस्मात् तेजः प्रार्थनीयं यशः प्रार्थनीयं तेजो वदिष्ये यशो वदिष्ये तर्हि विल इट बी प्यूर्ली kind of in the pursuit of bodily capability and also fame
न तपो वदिष्ये। जीवने यदा भोगः क्रियते किञ्चित् योगः अपि तेन सह भवेत्। तर्हि तपः अपि मम आवश्यकं, तपः अपि मम अनुकूलं भवतु। नाम मम जीवने यथा यथा अहं भोगं कुर्यां तथा तथा डीटाक्सिफिकेशन् इति उच्यते खलु। एतेषु दिनेषु जनाः डीटाक्स् कुर्वन्ति खलु, तदेव तपः। व्रतनियमा विशेषः, व्रतादिनियमाविशेषः, नियमविशेषः इति भवेत्। तत्र टैप् अस्ति। तर्हि जीवने भोगकाले अपि अहं गृहस्थः सर्वविध शरीरकान्तिं कीर्तिं च प्रार्थयामि, तेन सह जीवने तपः अपि अनुतिष्ठामि। तपः नाम किं? तपः नाम तत्र शरीरस्य शुद्धिः, शरीरस्य शुद्ध्यर्थं व्रतादिकं करणीयम्। अत एव नानाविध उत्सवाः भवन्ति, उत्सवेषु नानाविध व्रताचरणं क्रियते। तर्हि कुत्रचित् अस्माभिः उपवासः करणीयः, एकादश्यां तु कर्तव्यं तत्र उपवासादिकं। तर्हि तत्सर्वं करणीयं शरीरशुद्ध्यर्थं। तत्तत् ऋतु किं वदामः, ऋतु अनुगुणं तत्र दिनानुगुणं ऋत्वनुगुणं जीवनं करणीयं। तत्र तत्तत् काले व्रतानि करणीयानि, व्रताः करणीयाः, उपवासादिकं कर्तव्यं। पञ्चदशापि दिनानि, पक्षे विद्यमान पञ्चदशापि दिनानि केवलं भोगः वा न, एकस्मिन् दिने त्यागः, भोजनत्यागः तदपि करणीयं। तदा व्रतेन सह यः भोगार्थं प्रयत्नः, दट् विल् मेंटेन् द इक्विलिब्रियम्। तत्रापि बैलेन्स् अस्ति। पश्यन्तु, गृहस्थजीवने सर्वविध सुखमपि प्रार्थनीयं, तत् सन्दर्भे तत् शरीर सामर्थ्यमपि रक्षणीयं खलु। तदर्थं तत्र अशुद्धि निवारणार्थं यद्यत् कर्तव्यं, शनिवासरेषु अभ्यङ्गः, एकादश्यां तत्र उपवासव्रतं, नाना पूजादि सन्दर्भे नाना व्रतानि यानि करणीयानि तानि करणीयानि। तदा एव शरीरस्य शुद्धिर्भवति, सामर्थ्यं वर्धते। कायेन्द्रिय सिद्धिः अशुद्धिक्षयात् तपसः इति योगसूत्रे अपि उक्तं। काय इंद्रिय सिद्धिः अशुद्धिक्षयात् तपसः। तपः क्रियते चेत् किं भवति? शरीरस्य उपवासादि तपः यदा क्रियते तदा शरीरस्य अशुद्धिः निर्गता भवति। शरीरस्य अशुद्धिः निर्गता चेत् किं भवति? शरीरस्य सामर्थ्यं वर्धते। काय इंद्रिय सिद्धिः, काय शरीरस्य नानाविध सामर्थ्यं लभ्यते। इंद्रियाणि तत्र कर्मेन्द्रियाणि, ज्ञानेन्द्रियाणि, एतेषु सर्वेष्वपि सामर्थ्यं वर्धते। यदि सम्यक् मेंटेनेन्स् न क्रियते, सर्वविधमपि यन्त्रं नश्यति। एवमेव तपः इत्येतत् मेंटेनेन्स् कर्म, डिटाक्सिफिकेशन् कर्म। अतः तत् क्रियते चेत् अस्माकं कालखण्डस्य यस्मिन् कालखण्डे वयं स्मः तत् कालखण्डे सम्यक् जीवनं यापयितुं शक्नुमः इति। अतः तपो वदिष्ये, अनन्तरं ब्रह्म वदिष्ये। ब्रह्म वदिष्ये तर्हि जीवने एतदपि आवश्यकं। ब्रह्मशब्दस्य कः अर्थः? स्वाध्यायः। तदेव भाष्य अवलोकनस्य महत्त्वम्। ब्रह्मशब्दः सर्वत्रापि परमात्मसूचकः नास्ति। पूर्वसन्दर्भे पश्यन्तु, शर्म ब्रह्म प्रजापति इति आगतं। तत्र ब्रह्मशब्दस्य जगत्कारणं वस्तु इति अर्थः व्याख्याने उक्तः। अत्र पुनः वयं यदा आगच्छामः, कांटेक्स्ट स्पेसिफिक व्याख्यानम् अस्माभिः द्रष्टुं शक्यते। तर्हि अत्र ब्रह्मशब्दस्य स्वाध्यायः, वेदस्तत्त्वं तपो ब्रह्म, ब्रह्मा विप्रः प्रजापतिः तपः इति एते त्रयः अर्थाः भवन्ति। ब्रह्मशब्दस्य कः अर्थः? वेदः, तत्त्वं, तपः इति। सर्वत्रापि
तत्र ब्रह्मशब्दस्य एकः एव अर्थः इति नास्ति, सन्दर्भानुगुणम् अर्थः भिद्यते। अस्मिन् सन्दर्भे ब्रह्म शब्दस्य वेदः स्वाध्यायः इत्यर्थः। तर्हि मम जीवने यथा तेजः यशः तथा च तपः अस्ति, तथा मम जीवने स्वाध्यायः अपि भवतु इति प्रार्थना। नाम प्रतिदिनं वेदोच्चारणं, प्रतिदिनं शास्त्रपठनं, किञ्चित् किञ्चित्, बहु अधिकं नास्ति। अतएव ब्रह्मयज्ञः इति उच्यते। सन्ध्यावन्दनम्, अग्निकार्यं, ब्रह्मयज्ञः इति। तर्हि किञ्चित् अध्ययनं करणीयं। तत्र वेदे किमस्ति, उपनिषदि किमस्ति इति इदानीम्, अथवा रामायणस्य पारायणं, महाभारतस्य केषाञ्चन सर्गाणां पठनं, विराटपर्व अस्ति तस्य पठनं, नाना ग्रन्थाः सन्ति। विदुरनीतिः इत्यस्ति, कौटिल्य अर्थशास्त्रम् इत्यस्ति, समग्रजीवनं भागवतपुराणमस्ति, नारायणीयमस्ति। अतः तस्य स्वाध्यायः प्रतिदिनं किञ्चित् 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 आवृत्तिः करणीया। तदा एव अस्माकं पुनः यः न पठति, यः पठति लिखति परिपृच्छति पण्डितान् उपसेवते, सः जीवने तस्य दिनकर किरणैः नलिनी दलमिव विकासते बुद्धिः, विकासिता भवति बुद्धिः। यः नित्याध्ययनशीलः तस्य मनः विकसितं भवति, तस्य बुद्धिः विशाला भवति, नूतनान् विषयान् सः ग्रहीतुं जीवने अन्तर्भावयितुं शक्नोति। न मम पठनं विद्यालय संबद्धं, मम पठनं कार्यालय संबद्धं, नित्यं स्वकीयम् अध्ययनम् इति यदि किञ्चित् नास्ति तर्हि स्वात्मविकासः न भवति। अत्रापि अस्माकं भारतीय ऋषिपरम्परायां पठितुं बहु अस्ति। यथा मया उक्तम्, 18 विद्यास्थानानि सन्ति। 4 वेदाः, 6 वेदाङ्गानि, 4 उपाङ्गानि, 4 उपवेदाः, आयुर्वेदो धनुर्वेदः गान्धर्वश्चेति ते 3, अर्थशास्त्रं 4 तु विद्या ह्यष्टादशैव ताः इति नानाविधशास्त्राणि सन्ति। अतः किञ्चित् किञ्चित् एकैकं, न सर्वमपि शास्त्रं पठितुं न शक्यते। भवतु, मम अस्मिन् जन्मनि रामायणम् अहं पठामि, रामायणस्य किञ्चित् किञ्चित् पारायणम् अहं करोमि प्रतिदिनं। देर् शुड् बि सम्, यथा वदन्ति मी टैम् इति वदन्ति खलु मदर्थं समयः विनियोक्तव्यः इति। मी टैम् मध्ये किं करणीयं? मी टैम् मध्ये स्वाध्यायः करणीयः इति। इदानीं ट्रेण्डी टर्मिनालजीस् अस्ति, मी टैम्, यू टैम् इत्यादि, सर्वं ब्रह्मयज्ञः इति पदेन अस्माकं शास्त्रे तदेव उक्तमस्ति। तस्मात् वैयक्तिक अध्ययनं मम भवतु इति प्रार्थना। अनन्तरं भूतं वदिष्ये, 5 महाभूतानि मम अनुकूलानि भवन्तु, 14 भुवनानि मम अनुकूलानि भवन्तु, मम शरीरकान्तिः सिद्धा भवतु, मम यशः प्राप्तं भवतु, मम जीवने तपः भवतु, मम जीवने स्वाध्यायः भवतु, सत्यं वदिष्ये। यथार्थकथनं, सत्यं नाम यथार्थ नाम एतत् सर्वम् अस्ति, परन्तु वाक्शुद्धिर्नास्ति। मनसि किञ्चित् चिन्तयामि, वाचा अन्यत् प्रकटयामि, तथा न भवेत्। अतः यथार्थकथनम्, अत्रापि किञ्चित् उट्टङ्कनदोषः, यथार्थकथनम् इति भवेत्। अतः यथाभूतार्थस्य कथनं तत् करणीयम्। एतत् सर्वं वदिष्ये। नाम कश्चन ज्ञानसम्पन्नः भवति, परन्तु तस्य अभिव्यक्तिसमये तत्सर्वं शुद्धं नास्ति चेत्, नाम ट्याङ्क् यदस्ति गृहस्य ओवर् हेड् ट्याङ्क् सम्यक् अस्ति, परन्तु नलिका अशुद्धा चेत् प्रयोजनमस्ति वा? नास्ति। तस्मात् मम अभिव्यक्तौ अपि शुद्धिः भवतु इति प्रार्थना। सत्यं वदिष्ये, तादृशं वाचि अपि तादृशी शुद्धता भवतु इति प्रार्थना। एतत् सर्वं वदिष्ये, मम अनुकूलं भवतु इत्येतत् अहं प्रार्थयिष्ये। एतावत् पर्यन्तं वयं एतत् दृष्टवन्तः। अग्रे पुनः मन्त्रस्य अग्रिमः भागः
तेजो वदिष्ये, तपो वदिष्ये, ब्रह्म वदिष्ये, सत्यम वदिष्ये, तस्मा अहम उपस्तरणम मे प्रजायै पशूनां भूयादुपस्तरणमहं प्रजायै पशूनां भूयासम् इति अयं भागः। अयं भागः किं सूचयति इति चेत् एतादृशं सामर्थ्यं प्राप्य तस्मै यथोक्त मंत्राभिवदन सिद्ध्यर्थं तदाधारभूतं कर्म पंचम भागेन प्रार्थ्यते। नाम एतत् सर्वम् अनुकूलं भवतु इति प्रार्थितं। तादृश अनुग्रहः मम कदा सिद्ध्यति इति चेत् मया इदं यत् स्वीकृतं प्रवर्ग्य रूपं कर्म, तत् कर्माङ्गतया खलु एतत् सर्वम् उच्यते। तत् कर्म मया सम्यक् अनुष्ठितं भवेत् इति प्रार्थना। तस्मात् अहमिदमुपस्तरणं, तस्मै पूर्वोक्त भूतादि वदन सिद्ध्यर्थं। पूर्वोक्त नाम भूतं वदिष्ये, भुवनं वदिष्ये, तेजः, यशः, तपः इत्यादि तत्सर्वं यदि सिद्धं भवेत् तर्हि इदम् उपस्तरणम् उपस्तृणे, तर्हि इदं कर्म मदाधारभूतम् उपस्तृणे सम्पादयामि। यदि एतद् वेदोक्तं कर्म अहं सम्यक् करोमि तदा एतत् सर्वं सिद्ध्यति इत्यर्थः। आधारभूतं नाम भूतं, भुवनं, तेजः, यशः इत्येतत् सर्वं मयि सम्यक् भवेदिति चेत् तस्य एकम् उपस्तरणम्, all these should be there. What is the substratum? कर्म उपस्तरणम्। नाम यदि अहं प्रवर्ग्याख्यं कर्म सम्यक् करोमि तदा तादृश कर्मशालिनी मयि भूतं, भुवनं, तेजः, यशः, तपः, ब्रह्म, सत्यं सर्वं प्रतिष्ठितं भवति इति अर्थः। तर्हि एतत् किमर्थम् अहं प्रार्थयामि? एकं मम एतत् सर्वम् आवश्यकम् इति प्रजायै पशूनां मम उपस्तरणं यत् कर्म मया प्रार्थितं तेन मम केवलं क्षेमः न भवतु, मम प्रजानां पशूनाञ्च मम पुत्रपौत्रादीनामपि सामर्थ्यं सम्पादितं भवतु। मम पशवः ये सन्ति, गोमहिषादयः, अश्वऋषभादयः, ते सर्वेपि तत्र सुखं प्राप्नुवन्तु इति। अन्य आधार संभवेपि अहमेव प्रजानां पशूनां उपस्तरणम् आधारः भूयासम्। मम प्राणिनां यत् हितं यत् सुखं तत्सर्वं सिद्धं भवतु। यदि अन्यस्मात् अन्ये केचन आगत्य साहाय्यं न कुर्वन्ति अथवा लोके मम प्रजानां पशूनां सौख्यार्थम् अन्यस्मात् मूलात् यदि साहाय्यं नागच्छति तर्हि अहमेव तेषाम् उपस्तरणं भूयासम्। नाम मम अन्तःसामर्थ्येन अहं मम प्रजानां पशूनाञ्च रक्षिता भूयासम् इति स्वस्मिन् सामर्थ्यम् अत्र प्रार्थ्यते। प्रार्थनीयं सर्वं यदा प्रार्थ्यते तस्य आधारभूतं किम् इति चेत् आधारभूतं कर्म। यदि अहं कर्मशीलः तर्हि अहम् एतत् सर्वं प्राप्तुं शक्नोमि, अन्यथा केवलं दिवास्वप्नः भवति। यथा मया उक्तं वेदः वदति तदपि प्रार्थयतु एतदपि प्रार्थयतु इति, परन्तु कः प्राप्तं सर्वं रक्षितुं शक्नोति? यः परिश्रमशीलः, यः कर्मशीलः, यः कर्मठः, कर्मपरः, सः एव प्रार्थितं वस्तु परिरक्षितुं शक्नोति। अतः कर्मणा विना यस्य क्रियाशीलता नास्ति सः एतत् सर्वं प्राप्यापि तस्य प्रयोजनं न अनुभवति। तस्मात् कारणात् सर्वं प्रार्थयतु, सर्वस्य आधारभूत कर्म सामर्थ्यमपि प्रार्थयतु, येन स्वयमपि तेजः, यशः इत्यादि सर्वमपि प्राप्नुयाम्। मम प्रजानां पशूनां च अहं रक्षकः,
तेषां योगक्षेमपालकः भूयासम् इति अन्ततः सर्वमपि कर्माधारितम् इति स्वक्रियाधारितं. दिस् इस् नाट् अ ड्रीम् कैसल नाम आकाशे किञ्चित् निर्मीयते इति न, स्वकर्मसामर्थ्येन एतत् सर्वम् अहं सम्पादयामि इति वेरी वेरी रिफ्रेशिंग, वेरी वेरी काइंड ऑफ प्रैग्मेटिक. जीवने वयं साम्राज्यमपि निर्मातुं शक्नुमः यदि मयि तत् कर्म सामर्थ्यम् अस्ति. तस्मात् तादृश कर्म सामर्थ्यं मयि सिद्ध्यतु इति प्रार्थना. इतोपि कश्चन अन्तिमः भागः अस्ति अस्य मन्त्रस्य. तं भागम् अग्रे वयं पश्यामः. मन्त्रार्थ विवरणम् अत्र स्थगयामि. केऽपि प्रश्नाः चर्चांशाः सन्ति चेत् चर्चयितुं शक्नुमः. महोदय, एक प्रश्नमस्ति। उपस्तरणम् अर्थं कर्म वा? न, वदामि. उपस्तरणम् इत्यस्य बेसिस् इति अर्थः. पुनः पुनः आधारः इत्यर्थः उपस्तरणम्. अस्तु, तस्मा अहम् इदम् उपस्तरणम् उपस्तृणे. एक्चुअली तत्र अमृतोपस्तरणमसि इति वयं भोजनसमयेपि तद् वदामः. आरम्भे भोजन आरम्भे किञ्चित् जलं हस्ते स्वीकृत्य अमृतोपस्तरणमसि इति भोजनस्य एकम् उपस्तरणम् अस्माभिः सम्पादनीयम्. उदाहरणं, गृहं प्रति कश्चन अतिथिः आगच्छति. सः तस्य किं कुर्मः? उपविशतु इति सः भूमौ उपवेश्यते वा? नास्ति. किञ्चित् वयम् आसन्दं प्रसारयामः, कटं प्रसारयामः, कटं प्रसार्य तत्र तम् उपावेशयामः. तद् कटस्य प्रसारणं, प्रसारितकटः अस्ति खलु, तद् उपस्तरणं. तदुपरि सः अतिथिः उपविशति. एवमेव वयं यदा भोजनस्य आरम्भं कुर्मः तत्र मन्त्रम् उच्चार्य अमृतोपस्तरणमसि, तज्जलं मन्त्र अभिमन्त्रित जलमस्ति खलु, तत् अमृत उपस्तरणं. तन्नाम किम्, अस्माकं हानिः यथा न भवेत् तादृशः कश्चन मन्त्रमयः कटः, कटस्य उपरि भोजनं वयं स्थापयामः. नाम अन्तः यत् भोजनं वयं स्वीकुर्मः तस्य एकम् उपस्तरणं कल्पयामः. तदुपरि मन्त्रपूर्वक उपस्तरणं कल्पयित्वा तदुपरि आहारं संस्थाप्य अन्ते किं कुर्मः? अमृतापिधानमसि. अमृत अपिधानम्. आदौ अमृत उपस्तरणम्, अनन्तरम् अमृत अपिधानं मीन्स् क्लोसिंग इट. नाम अधः अपि मन्त्रपूतं जलम् आधारः, अनन्तरं भोजनं, तदुपरि अमृत अपिधानं. सो तर्हि आरम्भे मन्त्रः, अनन्तरं मन्त्रः, तन्मध्ये भोजनं. तादृश अभिमन्त्रितं भोजनम् अस्माकं शरीरे सुखं कल्पयति. यथा अत्र एवमेव अत्रापि भूतं भुवनं तेजः यशः इत्यादि यदस्ति तत् कुत्र स्थाप्यते चेत् स्थिरं भवति? एकं समीचीनम् उपस्तरणम् अस्ति चेत् तदुपरि एतादृश, इदानीं कश्चन अस्ति लोके, he inherits lot of property from his parents. कः तत्र आजीवनं सुखेन तत् वित्तं परिपालयितुं शक्नोति? यः इन्हेरिटेड वेल्थ सम्यक् वर्धयितुं शक्नोति सः तत् तेन सुखेन जीवनं कर्तुं शक्नोति. नाम तस्मिन् तत् कर्म सामर्थ्यम् अस्ति. तादृश उपस्तरणं तस्मिन् अस्ति, सः आन्तं सुखी भवति. परन्तु कश्चन भोगविलासशीलः अस्ति, सः योग्य कर्मानुष्ठाता नास्ति. सः तद् धनं प्राप्य किं भवति? एकवर्षे वा वर्षद्वये वा सर्वं नष्टं भवति. अतः उपस्तरणं नाम कर्म. तत् कर्म क्रियते चेत् एतत् सर्वं तदुपरि भूतं भुवनं तेजः यशः सर्वं भवति चेत् सः जीवने तत्सर्वं नैरन्तर्येण सुखम् अनुभवति इति. वेरी प्राग्मेटिक टीचिंग वयम् अत्र द्रष्टुं शक्नुमः. बहुत धन्यवादः.
महोदय, उद्यासं शब्दस्य अर्थः किम्? वदेयम् इत्यर्थः। वैश्वदेवीं वाचम् उद्यासं वदेयम् इत्यर्थः। धन्यवादः। वाचम् उद्यासं, वाचा वयं किं कर्तुं शक्नुमः? वाचा वाचा वयं वक्तुं शक्नुमः, आम्, तदेव उद्यासम्। धन्यवादः। महोदय, भवान् उक्तवान् प्राणायामजपः अस्ति खलु? ॐ भूः ॐ भुवः सुवः तपः सप्तविध पुनः वक्तुं शक्नोति वा? एक्सप्लेनेशन। भूः प्राणायामस्य विषये मया न कथितं। सप्तलोकाः, सप्त उपरितनलोकाः, सप्त अधस्तनलोकाः इति। तत् प्राणायामे तस्य कथं विनियोगः, तत् अत्यन्तं विस्तारः अस्ति तत्र विषयस्य। सप्तव्याहृतयः इति उच्यन्ते। भूः भुवः सुवः महः जनः तपः सत्यमिति सप्तलोकाः अपि एताः सप्तव्याहृतयः अपि। यथा वयं लोके बीजमन्त्रः इति वयं वदामः, ऐं क्लीं ह्रां ह्रीं इत्यादि वैदिकबीजमन्त्राणां इति तत्र नामधेयः। कदाचित् चतस्रः व्याहृतयः भवन्ति, भूः भुवः सुवः महः इति। पुनः अन्यः सम्प्रदायः अस्ति वेदे एव, सप्तव्याहृतयः इति, भूः भुवः सुवः महः जनः तपः सत्यमिति। एते तेषां व्याहृति शब्दस्य कः अर्थः इति चेत्, प्रथमम् एते शब्दाः उच्चारिताः, स भूरिति व्याहरत्, स भूमिमसृजत, स भुव इति व्याहरत्, सोऽन्तरिक्षमसृजत। नाम प्रथमम् एते शब्दाः आगताः, तदनन्तरं लोकाः उत्पन्नाः इति। ब्रह्म भूः इति शब्दम् उच्चारितवान्, तदनन्तरं भूलोकः सृष्टः। भुवः इति शब्दम् उच्चारितवान्, अनन्तरम् अन्तरिक्षलोकः सृष्टः। सः सुवः इति शब्दम् उच्चारितवान्, अनन्तरं द्युलोकः सृष्टः। इत्येवं ब्लूप्रिंट, mantrika blueprint for later creation. So very potential words which leads to something useful created later. तदेव व्याहृति शब्देन उच्यते, तदेव बीजमंत्र शब्देन उच्यते। तेषां सप्तव्याहृतीनां प्राणायामे विनियोगः। सव्याहृतिं सप्रणवान् गायत्रीं शिरसा सह त्रिः पठेद् आयत प्राणः प्राणायामस्य उच्यते इति मनुस्मृतौ अस्ति। तन्नाम प्राणं अन्तः आचम्य ओम भूः इत्यादि उक्त्वा, अनन्तरं गायत्री मन्त्रं पठित्वा, गायत्री शिरः इति एकः भागः अस्ति, तत् पठित्वा त्रिवारं पठित्वा अनन्तरं प्राणस्य तत्र निश्वासः करणीयः इति अस्ति। तत् किमर्थम् इति चेत् समग्र प्रपञ्चे ओंकारः प्रसृतः अस्ति, परमात्मा प्रसृतः अस्ति इति एतद् भावनायाः विस्तारार्थं प्राणायाम संदर्भे सप्तव्याहृतीनां पठनं क्रियते। तत्र विस्तारः किमर्थं करणीयः चित्तस्य चिन्तनस्य इति चेत्, यथा यथा अनन्तसमापत्तिः इत्युच्यते, यथा यथा चित्तम् अथवा विशालं भवति, तत्र विद्यमानः क्लेशः न्यूनः भवति इति तां भावनां मनसि आधातुं तत्र प्रणव व्याहृति पुरस्सरं तत्र प्राणायामस्य पठनं क्रियते। संक्षेपेणैव उक्तवान्, एतस्य विषयविस्तारः इतोपि करणीयः। प्राणायाम मन्त्रार्थः तत्र किमर्थं सप्तव्याहृतयः इति सूचनामात्रं मया दत्ता अस्ति। तस्य विषयविस्तारः सन्दर्भान्तरे अहं कथयिष्यामि, परन्तु सर्वस्यापि अर्थः अस्ति, प्रयोजनमस्ति इत्येतावत् अस्मिन् सन्दर्भे वक्तुम् इच्छामि। धन्यवादः। अन्ये केऽपि न प्रश्नाः सन्ति चेत् स्थगयामः। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। सर्वं श्रीकृष्णार्पणमस्तु।
धन्यवादः। धन्यवादः धन्यवादः महोदय। धन्यवादः महोदय। महोदय, अनेके धन्यवादः। धन्यवादाः। धन्यवादः महोदय। धन्यवादः।